गीतानि परासुव यद्भद्रं तन्नासुव ॐ हिरण्यगर्भ संवत्ताग्रे भूतस्य जातपतिरेकासीत् स दादा पृथिवीं धामुते मां कस्मै देवाय हविषा विधेमः ॐ य आत्मदा वरदा यस्य विश्ववासदे वत्सं यस्य देवा यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेमः ॐ यः प्राणदो निवसतो महित्वे इन्द्राजा जगतो बभूवः य ईशे अस्य द्विपदः चतुष्पदः कस्मै देवाय हविषा विधेमः ॐ येन जमुग्रा पृथिवीं च दृढा येन स्वसवितं येन नाप ॐ अन्तरिक्षे रजसो विमानं कस्मै देवाय हविषा विधेमः ॐ प्रजापते न तदेतान्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तनो अस्तु वयं श्यामपतयो नृणाम् ॐ सानो बन्धुर्जनिता सविधाता धामानि वेदपुण्यानि विश्वा यत्र देवा अमृतसाना अमृतमानसाना स्थिते धामन्यधैर्ययत्नः ॐ अग्ने नयः सुपता राये अस्मान् विश्वानि देवा वैनानि विद्वानः युयोध्य स्म जुहुराणमेनो युष्ठान्ते नम उक्तिं विधेम। अब है